ओम श्रौत्रार्हन्ति जनिर्गुण्यैर्महर्षिभिर्हृदिमन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 31 पाठः गतपाठः प्रवृत्तः। अस्मिन् 31 पाठे सर्वादौ तत्र लटश्चतुर्शानचापप्रथमासमानाधिकरणे इति सूत्रस्य उदाहरणचर्चा अस्माभिः कृता। पचन्तं चैत्रं पश्य इत्यत्र अप्रथमासमानाधिकरणत्वं भवति इति कृत्वा तत्र शत्रुप्रत्ययः पचदहतोः भवति। पचन्तम् इति द्वितीयाविभक्तेः एकवचने रूपं च साधितं। ततः आनेमुकु इति अग्रिमं सूत्रम् अस्माभिः पठितं। तत्र अदन्तस्य अङ्गस्य मुमागमः स्यादाने परे इति सूत्रस्य अर्थः दृष्टः। तत्र पचमानं चैत्रं पश्य इति उदाहरणं शानजन्तम् अस्माभिः दृष्टं। ततः लडित्यनुवर्तमाने पुनर्लड्ग्रहणम् अधिकविधानार्थम् इति तत्र उक्तम्। तेन प्रथमासमानाधिकरण्येऽपि क्वचित् इति उक्तम्। अतः सन् ब्राह्मणः इत्यत्र असधातोः शत्रन्तः सन् प्रयोगः साधितः। अत्र वार्तिकं पठितं। माञ्ञाक्रोशे इति वाच्यं मा जीवन्यः परावज्ञा दुःखदग्धोऽपि जीवति। अत्र आक्रोशे गम्यमाने धातोः शत्रुप्रत्ययः अस्माभिः दृष्टः। ततः माङिनुङ् इति प्राप्ते एतद्वचनसामर्थ्यात् लट् इति तत्र उक्तं। तदनन्तरं सम्बोधने च इति सूत्रं पठितं। सम्बोधने अपि लटः स्थाने तत्र शत्रु इति प्रत्ययः भवति शानच् इति च। अतः हे पचन् हे पचमाना इति रूपं तत्र साधितम्। एकमेकं रूपम् उभयत्र साधितं। तदनन्तरं लक्षणहेतोः क्रियायाः इति अग्रिमं सूत्रं पठितं। क्रियायाः परिचायके हेतौ चार्थे वर्तमानात् धातोः लटः शतृशानचौ स्तः इति अर्थः पठितः। शयाना भुञ्जते यवनाः अर्जयन् वसति हरिं पश्यन् मुच्यते इति इमानि उदाहरणानि क्रमशः उक्तेषु अर्थेषु दृष्टानि। अत्र हेतुः फलं कारणञ्च भवति इत्युक्तं। ततः प्रपीयमाणः इत्यत्र कृत्यचः इति पठिता णत्वव्यवस्था स्मृता। अथवा अस्मिन् उदाहरणे तेन नाम प्रीयमाण इति उदाहरणे कृत्यचः इत्यनेन णत्वं विहितं। ततः शानचः प्रसङ्गः अस्ति अत्र इति कृत्वा तत्सम्बद्धं सूत्रम् ईदासः इति पठितम्। आसः परस्य आनस्य ईत् स्यात् इति ईदासः इत्येतस्य सूत्रस्य अर्थः दृष्टः। आदेः परस्य आसीनः इति उदाहरणञ्च तत्र दृष्टं। ततः विदेः शत्रुवसुः इति सूत्रं पठितं। वेत्तेः परस्य शत्रुवसुरादेशो वा स्यात् इति तत्र सूत्रस्य अर्थः दृष्टः। विद्वान् इति वस्वादेशपक्षे तदभावपक्षे विदन् इति पठितं। ततः विदुषी इति स्त्रियां ङीबन्तः प्रयोगः दृष्टः। ततः सूत्रं पठितं तौ सत् इति। तौ शतृशानचौ सत्संज्ञौ स्तः इति सूत्रस्य अर्थः दृष्टः। अस्य प्रयोजनं तु नाम अस्याः सत्संज्ञायाः प्रयोजनं तु लटः सद्वा इति पठितम् अग्रे। तत्र लटः स्थाने सत् इति विकल्पेन भवति। एषा व्यवस्थितविभाषा भवति इत्युक्तं।
तेन अप्रथमासमानाधिकरण्ये प्रत्ययोत्तरपदयोः सम्बोधने लक्षणहेत्वोश्च नित्यम् एषु एषु विषयेषु गम्यमानेषु नित्यं सदादेशः लृटः भवति इति। करिष्यन्तं करिष्यमाणं पश्य, करिष्यतोपत्यं कारिष्यतः, कारिष्यद्भक्तिः, हे करिष्यन्, अर्जयिष्यन् वसति इति इमानि रूपाणि अत्र क्रमशः दृष्टानि। ततः प्रथमासमानाधिकरण्येऽपि क्वचित् करिष्यतीति करिष्यन् इति तत्र इदं च रूपं तत्र पठितम्। ततः पूङ् यजोः शानन् इति सूत्रं पठितं। तत्र उक्तं वर्तमाने नाम पूङ् अपि च यज् धातोः शानन् इति प्रत्ययः वर्तमानार्थे गम्यमाने भवति इत्युक्तं। पवमानः, यजमानः इति उदाहरणद्वयं पठितं। कर्तृ एव अत्र शानच् भवति, लटः तु अयम् आदेशः न इत्युक्तम्। ततः ताच्छील्यवयोजनशक्तिषु चानश इति सूत्रम् अस्माभिः पठितम्। उदाहरणानि अस्य पठ्यमानानि सन्ति। तत्र ताच्छील्यादिषु अर्थेषु द्योत्येषु कर्तृशानच् प्रत्ययः धातोः भवति इत्युक्तं। भोगं भुञ्जानः नाम भोगस्य नाम भोगं कर्तुं शीलम् एव यस्य वर्तते, नाम स्वभावः एव यस्य वर्तते। अतः तादृशे अर्थे प्रकृते भुजधातोः चानश् प्रत्ययः अस्माभिः अत्र पठितः। भोगं भुञ्जानः इति तत्र रूपं साधितम्। अस्यापि प्रवृत्तिः आत्मनेपदी धातोः एव भवति, अतः तनानामात्मनेपदम् इति उक्तत्वात्। ततः एतावत्पर्यन्तः मूलभागः गते पाठे पठितः। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। तत्र पूङ् यजोः शानन् पञ्चम्यर्थे षष्ठी वर्तमाने इति शेषपूर्णमिदं वर्तमाने लट् इत्यतस्तदनुवृत्तेरिति भावः, लट् ग्रहणं तु निवृत्तं। ततश्च अणुलादिवत्सु अणुलादिवत् स्वतन्त्रोऽयं न तु शत्रादिवल्लादेशः, तथा च कर्तर्येवायं न तु भावकर्मणोः। न च लादेशत्वाभावे सोमं पवमान इत्यत्र कर्मणि षष्ठी स्यादिति वाच्यं। न लोक इति सूत्रे तन्निति प्रत्याहारः इत्युक्तत्वात् ताच्छील्य चानशि चशावितौ भोगं भुञ्जान इति भोगशील इत्यर्थः इति। एतावत्पर्यन्तं व्याख्याभागं च वयं गते पाठे पठितवन्तः। अयम् अस्मत्क्रमे 31 पाठः पूर्वकृदन्तप्रकरणस्यास्य प्रवृत्तः अभूत्। अधुना तावत् अस्माकं क्रमे 32 पाठः पूर्वकृदन्तप्रकरणस्यास्य आरब्धः भवति। तत्र अग्रे नाम ताच्छील्यवयोजनशक्तिषु चानश् इत्येतस्य सूत्रस्य अस्माभिः उदाहरणान्तरम् अधुना द्रष्टव्यं वर्तते। तत्र कवचं बिभ्राण इति व्याख्याता कथयति। इदं वयोवचनसम्बद्धम् उदाहरणं वर्तते सूत्रे, एवं किल? किमुक्तं कवचं बिभ्राण इति? तर्हि कथयति यौवनबलादिति भावः इति कथयति। तत्र युद्धार्थं युद्धे युवानः गच्छन्ति। वयसि अधिकाः चेदपि तेषु युवत्वं तु भवत्येव। अतः तत्र तस्मिन् युद्धे आत्मरक्षार्थं
कवचस्य धारणं कृतवान् अस्ति। अतः तत्र भ्रियधारणपोषणयोः इति धातोः चानश् भवति। समीचीनं। ताच्छील्य इत्यादि सूत्रेण चानश् भवति। भृ आना जुहोत्यादिगणस्थः अयं धातुः भवति। अतः शप् भवति। तस्य जुहोत्यादिभ्यः श्लुः इत्यनेन श्लू भवति। श्लौ इत्यनेन द्वित्वं भवति। अभ्यास ऊर्धत्वम् इत्यादिकं भवति। ततः अभ्यासस्य इत्वं भ्रियाम् इत्यनेन भवति। बिभ्रु आन। सम्यक्। प्रकृते सार्वधातुकमपि इत्यनेन निदोदभावः भवति। ङिति च इत्यनेन गुणनिषेधः भवति। अतः गुणः न भवति, यण एव भवति। बिभृ आन, बिभ्राण, ततः णत्वे सति बिभ्राण इति प्रयोगः सिद्धः भवति। बिभ्राणः, बिभ्राणौ, बिभ्राणः, बिभ्राणाः। अथवा शरीरे युवावस्थायां तत्र विशिष्टं तेजः, विशिष्टा प्रबला च रोगप्रतिरोधकशक्तिः अपि अस्माकं कवचभूता एव भवति। अतः तादृशविवक्षायाम् अपि कवचं बिभ्राणः इति वक्तुं शक्नुमः। अत्र वयोवचनार्थः गम्यमानः वर्तते इति कृत्वा भृ धातोः चानश् इति प्रत्ययस्य उदाहरणमिदं भवति। वयोवचनशक्तिषु अन्तिममस्ति शक्तिषु, नाम शक्त्यर्थः वर्तते। तत्र उदाहृतं शत्रुं निघ्नानः, कोऽर्थः? निहन्तुं शक्ति इत्यर्थः कथ्यते। अतः परत्वाभावान् नमुकु इति धातुः कः? हन् इति धातुः वर्तते। अतः हन् धातोः तदेव चानश् इति भवति। आन इति अवशिष्य निहन् आन। शप् आगच्छति तस्य अधिप्रत्ययशपः इत्यनेन लुग् भवति। गमः नजनखनगसां लोपः ङित्यनेन उपधः अकारस्य लोपः भवति। होहन्तिर्णन्येषु इत्यनेन कुत्वं भवति। सम्यक्। निघ्न आन, निघ्नान विभक्तिकार्ये कृते निघ्नानः, निघ्नानौ, निघ्नानाः इत्यादीनि अत्र उदाहरणानि भवन्ति। व्याख्याता कथयति चानशः लादेशत्वाभावात् आत्मनेपदत्वात् परस्मैपदिभ्योऽपि प्रवृत्तिः। ओ तथा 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 सम्यक्। अयं लादेशः नास्ति। कः? चानश। परन्तु तथा चेत् शानन्नपि लादेशः नास्ति खलु, सोऽपि साक्षात् विहितः लटः स्थाने नास्ति। अतः तत्सन्दर्भे अपि अयं विषयः अवगन्तव्यः खलु। चानशः लादेशत्वाभावात् आत्मनेपदत्वात् अनात्मनेपदत्वात् परस्मैपदिभ्यो विवृत्तिः। अतः तत्र अस्माभिः लफ् परस्मैपदं तदनन्तरं तानामात्मनेपदम् इति खलु पठितं। तत्रापि लादेशस्यैव विशेषः वर्तते। तं प्रत्याहारः शानचकानचौ चैतत्संज्ञाः स्युः इति उक्तं तत्र। काशिकायां तु तङ् इति प्रत्याहारः नवानां वचनानाम् आनः इति शानचकानचोर्ग्रहणं पूर्वेण परस्मैपदसंज्ञायां प्राप्तायां तानयोरात्मनेपदसंज्ञा विधीयते। वस्तुतः तत्र शानचलादेशभूत एव ग्राह्यः इति लफ् परस्मैपदं सत्यं सत्यं। तत्र इदं यद्वितीयं सूत्रमस्ति खलु अस्माकं तानामात्मनेपदं, तत्र लः इत्यस्य अनुवर्तनं भवति खलु। अतः लस्य स्थाने यः विहितः तङ्, यः च आन, तस्मात् न तस्य आत्मनेपदसंज्ञा। तर्हि प्रकृते गतसूत्रेण विहितः शानन्, प्रकृतसूत्रेण च विहितः चानश्, अनयोः तु लादेशत्वं नास्ति खलु। लादेशत्वं नास्ति इति कृत्वा लादेशाभावे प्रकृते नाम अनात्मनेपदत्वं भवति।
यतः तनानामात्मनेपदम् इत्यत्र अस्य परिगणना न भवति। अतः परस्मैपदिभ्योऽपि प्रवृत्तिः इति विशेषः कश्चन अस्माभिः वस्तुतः शाननः विषयेपि अवगन्तव्यः। चानशः विषये यथा तथा, यतः लटः स्थाने नायमादेशः चानश्, एवमेव शाननपि लटः स्थाने आदेशः नास्ति। अतः परस्मैपदिभ्यो धातुभ्यः भवितुमर्हति इति भावः। एवं खलु हन् धातुः परस्मैपदी एव खलु। अतः अयं विषयः अत्र उच्यमानः वर्तते। अस्तु इति एतावान् विशेषः ताच्छील्यवयोजनशक्तिषु चानश् इति सूत्रगतः भवति। अधुना वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं प्रति इङ्गितं करोति। इन्धार्योः मूले पश्यामश्चेत् इन्धार्योः शत्रकृत्थृणि, इन्धार्योः शत्रकृत्थृणि। तत्र सूत्रे इन्धार्योः इति नैव एवं षष्ठीविभक्तेः द्विवचनान्तं भवति। पञ्चम्यर्थे षष्ठीति कथयिष्यति व्याख्याता। इङ् च धारिश्च इन्धारी इङ्धारी तयोः इङ्धार्योः। अस्तु, ततः द्वितीयं पदं भवति शत्रु इति लुप्तप्रथमान्तं, लुप्तप्रथमाकं वा अकृच्छ्रेणी इति सप्तम्यन्तं पदं भवति। व्याख्याता कथयति शत्रु अकृच्छ्रेणीच्छेदः, नाम शत्रु इति भिन्नं पदम्, अकृच्छ्रेणी इति भिन्नं पदम्, इन्धार्योः इति तु भिन्नं पदम् अस्ति एव। कथयति अकृच्छ्रम् अदुःखं, कृच्छ्रं दुःखं, सम्यक्। तदस्यास्तीति अकृच्छ्री, सम्यक्। ततः अग्रे कथयति इङ् धारी अनयोः द्वन्द्वात् पञ्चम्यर्थे षष्ठी। एवं खलु। इतः अपि पूर्वं न कृच्छ्रम् अकृच्छ्रं नैतत्पुरुषेणापि एतद् विगृहीतुं शक्यते। अत इनिठनौ इत्यनेन इनि प्रत्ययः अकृच्छ्रशब्दात् अत्र विहितः वर्तते इति भावः। समीचीनं। ततः सूत्रार्थः द्रष्टव्यः। तत्र उक्तं खलु आभ्याम्, आभ्यां नाम इन्धारिभ्यां शत्रु स्यात्। शत्रु इति प्रत्ययः भवति अकृच्छ्रिणि कर्तरि, एवं खलु। कष्टसाध्यक्रियारहितः कर्ता यदि स्यात् तदा। उदाहरणे इतोपि स्फुटी भविष्यति विषयः। तर्हि तत्र कथयति व्याख्याता अधीयन् इति, नाम इङ् धातोः तत्र शत्रुप्रत्ययस्य इदम् उदाहरणमुच्यते। कथयति सुखम् अध्येत इत्यर्थः। अध्येता इति अस्ति, ततः गुणः अस्ति इत्यर्थः इत्येतस्य। सुखम् अध्येता, अधीयन्। वस्तुतः यः तु शत्रुप्रत्ययः लटः शतृशानचौ इत्यादिना विधीयते तथा तत्र चेत् आत्मनेपदित्वमेव भवति। अतः शानच एव तत्र प्रवृत्तिः भवति, अधीयानः इति भवति। अयं तु शत्रुप्रत्ययः लादेशभूतः नास्ति, सम्यक्। अतः अपि च इङ् धातोः विशेषेण विहितः वर्तते। अतः सुखम् अध्येता। धारिधातोः उक्तं धारयन्, सुखेन धारयिता इत्यर्थः। दलकृत्यं मूले उक्तं वर्तते किम् अकृच्छ्रिणि, किं कृच्छ्रेण अधीते धारयति।
अत्र चेत् तत्र कृच्छ्रेण अधीते इति वाक्यमेव वक्तव्यम्। अपि च धारयति इति क्रियापदमेव वक्तव्यम्। सम्यक् शत्रुप्रत्ययस्य तत्र प्रवृत्तिः न भवति। समीचीनम् इति अयं कश्चन विशेषः इन्धार्योः शत्रुकृच्छ्रिणि इति सूत्रे भवति। अग्रिमं सूत्रम् अधुना वयं पठामः। अग्रे सूत्रं भवति द्विषो मित्रे इति। तत्र द्विषः इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तम्। अमित्रे इति च सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तम्। तत्र साक्षात् अव्यवहितम् अग्रिममेव सूत्रमिदं भवति। इन्धारयोः शत्रुकृच्छ्रिणि इत्यस्मात् शत्रु इति अनुवर्तते, धातोः प्रत्ययः परश्च इति यथा पूर्वम् अत्रापि सम्बध्यते। तत्र मूले तु साक्षात् उदाहरणं दत्तं, व्याख्याता कथयति द्विषः शत्रुप्रत्ययः स्यात् अमित्रे कर्तरि इत्यर्थः। द्विषन् शत्रुः इति। सम्यक्। अयमपि तत्र लटः स्थाने विहितः आदेशः नास्ति। अत्र अमित्रार्थे शत्रुप्रत्ययः विशेषेण स्वातन्त्र्येण विहितः वर्तते। द्विषन् शत्रु तत्र सन्धिकार्यमस्ति, परन्तु द्विषन् इति शत्रन्तः प्रयोगः, द्विषत् इति शब्दः सिद्धः भवति, तस्य शत्रन्तः अयं प्रयोगः भवति। द्विषन् शत्रुः। सम्यक्। अपि च द्विषन् शत्रुः अत्र धातुः द्विष इति भवति खलु, अत् इति भवति। अत्र लघुपदगुणः तु न भवति, वा न वा? तस्य निषेधः कथम् इति चेत् अदादिकः खलु अयं धातुः, तद् अधिप्रभृतिभ्यः शपः, तस्य लुक् भवति, शपः लुक् भवति। द्विष अत् शत्रुप्रत्ययः इदानीम् अग्रे अस्ति, तस्य अत् इति अवशिष्यते। सम्यक्। अतः सार्वधातुकमपि इति तस्य ङिद्वद्भावात् लघुपदगुणः यः प्राप्तः भवति सः निषिध्यते। सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रे अग्रिमं सूत्रं प्रति व्याख्याता इङ्गितं करोति। सुयो यज्ञ। मूले पश्यामश्चेत् सूत्रं भवति सुयो यज्ञसंयोगे इति। तत्र यज्ञेन संयोगः यज्ञसंयोगः, तस्मिन् यज्ञसंयोगे इति। सूयः इति पञ्चम्यन्तम् एवम् उक्तमेव, यज्ञसंयोगे इत्यस्यापि विग्रहः उक्तः। अग्रे कथयति यज्ञसंयुक्ते अभिषवे, व्याख्याता कथयन्नस्ति। ततः पूर्वमत्र किं किम् अनुवर्तते इत्यपि अवधेयम्। इन्धारयोः शत्रुकृच्छ्रिणि इत्यतः शत्रु इति अनुवर्तते, धातोः प्रत्ययः परश्च, एते च अधिकाराः अत्र सम्बध्यन्ते। आम्, अग्रे किमस्ति? सुयो यज्ञ। यज्ञसंयुक्ते अभिषवे, अभिषवः नाम स्नानमित्यपि अर्थः भवति खलु। यज्ञसंयुक्ते अभिषवे वर्तमानात् सुनोतेः शत्रुप्रत्ययः इत्यर्थः, वा न वा? ततः संयोगग्रहणं यज्ञस्वामिपरिग्रहार्थं तेन याजकेषु न भवति, नाम यज्ञस्वामिनि गम्यमाने भवति। तत्र सुन्वन्नित्येकवचनान्तं दर्शपूर्णमासज्योतिष्टोमादिविषयम् एककर्तृत्वात्, बहुवचनान्तं तु सत्रविषयमेव, तेन ऋत्विजामपि यजमानत्वादिति मत्वा आह सर्वे सुन्वन्त इति।
सर्वे यजमानाः सावित्रिणः, सर्वे सुन्वन्तः इति अस्ति वस्तुतः अत्र प्रयोगः। सुन्वन्तः सर्वे यजमानाः सत्रिणः, एवं खलु। सर्वे यजमानाः ये सन्ति ते सर्वेपि यज्ञसत्रे दीक्षिताः वर्तन्ते इत्यर्थः। अत्र सुन्वन्तः इत्यत्र शु धातुः भवति, तस्य सु इति आयाति, सत्त्वं विधाय शत्रुप्रत्ययः भवति सु अत्। स्वादिभ्यः श्नु इति विकरणप्रत्ययः श्नु इति भवति, सु नु अत् यण सुन्वत्। ततः नुमादिकं कृत्वा विभक्तिकार्यञ्च कृत्वा सुन्वन् सुन्वन्तौ सुन्वन्तः इत्यादयः प्रयोगाः भवन्ति। यज्ञसंयोगार्थः तु अपेक्षितः इति अयं विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। व्याख्याता इङ्गितं नैव, समग्रं सूत्रम् एव पठन् अस्ति। मूलेपि सर्वं सूत्रं दृश्यते। सूत्रं भवति एवम्: अर्हः प्रशंसायाम् इति। सम्यक्। अर्हः इति पञ्चमी, व्याख्याता साक्षादेव कथयति। प्रशंसायाम् इति तु सप्तमी। शत्रुप्रत्ययः इति शेषः, नाम अर्हधातोः शत्रुप्रत्ययः प्रशंसार्थे गम्यमाने भवति इति भावः। तत्र श्रौत्रार्हन्ति, तत्र भिन्नः विषयः आसीत् वा इति। अस्तु, तर्हि प्रायः अयमेव विषयः आसीत्, प्रशंसार्थे शत्रुप्रत्ययः तत्र द्रष्टव्यम् इतोपि एकवारं भवतु। तर्हि अर्ह शत्रु, तस्य अत् अवशिष्यते। अर्ह अत् अर्हत्, ततः तत्र अर्हन् इति प्रयोगः सिद्धः भवति। विभक्तिकार्यादिकं कृत्वा अर्हन् अर्हन्तौ अर्हन्तः। व्याख्याता कथयति अर्हन् इति पूजां प्राप्तुं योग्यः इत्यर्थः। अत्र प्रशस्तस्य एव पूजायोग्यत्वात् प्रशंसा गम्यते। अस्तु, इदानीम् अग्रिमं सूत्रं पठनीयं। मूले व्याख्यायाञ्च उभयत्र समग्रं सूत्रं पठ्यमानमस्ति, पठामः। मूले तु सर्वदा समग्रमेव पठ्यते, परन्तु व्याख्यायामपि समग्रं सूत्रं पठ्यमानम् अस्ति। साक्षात् अव्यवहितम् अग्रिमं सूत्रमेव भवति। आक्वेस्तच्छील तद्धर्म तत्साधुकारिषु इति। समीचीनम्। अत्र सूत्रस्य पदच्छेदः द्रष्टव्यः। प्रकृते आ इति तु अव्ययपदं भवति। सम्यक्। क्वेः इति पञ्चम्यन्तं, क्वि इत्येतस्य पञ्चम्यन्तं भवति। तद्धर्म तच्छील तद्धर्म तत्साधुकारिषु इति। एवं खलु। सः शीलं यस्य तच्छीलं तच्छीलम्, एवं खलु। तच्छीलं तद्धर्मा च तत्साधुकारी च। तद्धर्म तच्छील तद्धर्म तत्साधुकारिणः तेषु तच्छील तद्धर्म तत्साधुकारिषु इति त्रयः अर्थाः अत्र विशेषेण वर्तन्ते। सम्यक्। तस्य शीलं तच्छीलम् अपि च तद्धर्म तच्छील तद्धर्मः, सः धर्मः यस्य सः तद्धर्म साधु करोति इति साधुकारी। सुप्यजातो निस्ताचिल्यते णिन्यन्तः अयं प्रयोगः इति चिन्तयामः। भवतु। व्याख्याता कथयति आङ् विधौ आङ् अभिविधौ, नाम प्रकृते आङ् अभिविधौ वर्तते। अभिविधिः तेन सह, मर्यादा तेन विना इति पूर्वं पठितं खलु अस्माभिः।
तर्हि अग्रे कथयति। तदाह किमभिव्याप्येति, नाम आङ् अभिविधौ अस्ति, तर्हि किम् अभिव्याप्य, क्षन्तव्यः, किम् इति न, क्विपम् अभिव्याप्य। तत्र इतः परं सूत्रमेकं पठिष्यते। तत्र व्याख्याता कथयन् अस्ति, भ्राजभासधुर्विद्युतोर्जीप्रूजुग्रावस्तुवः क्विप। पश्यन्तु, आक्वेस्तच्छीलतद्धर्मतत्साधुकारिषु इति सूत्रं तु द्वितीयपादे, नाम तृतीयाध्यायस्य द्वितीयपादस्य 34-शततमं सूत्रं वर्तते। सम्यक्। भ्राजभासधुर्विद्युतोर्जीप्रूजुग्रावस्तुवः क्विप इति च सूत्रम्, एतत् सूत्रं तु 77-शततमं सूत्रं वर्तते। सम्यक्। अतः नाम तत्र क्विप् प्रत्ययः विधीयते। स्थेषभासपिसकसोवर्च ञश्च यङः भ्राजभास इत्यादि एवं रीत्या सर्वाणि सूत्राणि एकवारं पारायणीकुर्मः वा। आक्वेस्तच्छीलतद्धर्मतत्साधुकारिषु तृन् अलङ्क्रिय निराक्रिय प्रजनोत्पचोत्पतोन्मदरुच्चवत्र वृद्धुसहचर इष्णुच णेश्छन्दसि। अत्रापि पठिष्यन्ते इमानि सूत्राणि अग्रे। भुवश्च ग्लाजिस्थश्च स्नुः त्रसि गृद्धि धृषिक्षपेः क्नुः शमित्यष्टाभ्यो घिनुन् सम्प्रचानुर्धाङ्यमाङ्गे सपरिसंसृज परिदेवी संज्वर परिक्षिप परिरट परिपद परिदः परिमोह दुषद्विषद्रुह दुह युज क्रीड विज विजा विज क्रीड विविच त्यजरज भजाति जरापचरामषाभ्याः हनश्च वौ कषलसकत्थसृम्भः अपेचरशः प्रेरपसुरुद्रो मथवदवसः निन्दहिंसक्लिशखादविनाश परिक्षिप परिरट परिवादिव्याभाषा सूयोमि देवी कृक्षौश्चोपसर्गे चलनशब्दार्थात् कर्मकाद्युच अनुदात्ते तश्च हलादेः जुसङ्क्रम्य दन्द्रम्य सृगृधिज्वलशुचलशपदपदः क्रुधमण्डार्थेभ्यश्च नयः सूददीपदीक्षश्च लशपदपदस्था भूवृष हनकमकमश्रुभ्य उकैं जल्पभिक्षकुट्टलुण्डवृंशाकन् प्रजोरिणिः जीदृक्षिविषीण्वमाव्यथाव्यमपरिभूवृतुभ्यश्च स्पृही गृहीपदिदैनिद्रान्द्राशुद्धाभ्य आलुच दाधेषसिषदतोरुः सृगस्य दःकमरच भञ्जभासमिदो घृच विधिविच्छिदेः कुरुच इण्णशिजिसर्तिभ्यः कुरप गत्वरश्च जागरूकः। एवं खलु। यजजपदशां यङः नमिकम्पि स्म जसकमहिंसदीपोरः स्नाशंसभिक्षुः। एवं खलु। बिन्दुरिच्छुः क्याच्छन्दसि आदृहमजनः कीनौ लिट्च स्वपितृशोर्नजिं श्रुवन्द्योरारुः बिह्यः कृक्लुक्नौ स्थेषभासपिसुसो वर्च यश्च यङः भ्राजभासधुर्विद्युतोर्ब्रूजुरावस्तुवः क्विप्। सम्यक्। एतावत् तम् अभिव्याप्य, यथा अभिविधौ आङ् अस्ति अत्र इत्युक्तं खलु, तेन सह, तर्हि क्विपि विधायकं तत्सूत्रमपि अत्र अन्तर्भवति इति भावः। एवं खलु। कथयति, तत्र ताच्छीलिकाः प्रत्ययाः प्रायेण सोपसर्गेभ्यः न इति आढ्यसुभगस्थूल इति सूत्रे भाष्ये स्पष्टं। तच्छीलः स्वभावः फलम् अनपेक्ष्य स्वभावादेव प्रवर्तमानः इत्यर्थः। सः धर्मः यस्य सः तद्धर्म खधर्मोऽयम् इति प्रवर्तमानः। खधर्मः वा स्वधर्मः वा इति, स्वधर्मस्तु न दृश्यते, खधर्मोऽयम् इति प्रवर्तमानः। तस्य धात्वर्थस्य साधुकर्ता तत्साधुकारी। सम्यक्। नाम एते तत्र त्रयः अर्थाः अत्र वर्तन्ते। इतः आरभ्य एषु त्रिषु तच्छीलादिषु अर्थेषु तच्छील तत्साधुकारिषु, एवं खलु, इति त्रयाणाम् अर्थानाम् अग्रे विषयः वर्तते। क्विप् प्रत्ययविधायकं सूत्रम् अभिव्याप्य इति अधिकारः एषः वर्तते। सम्यक्। अग्रे सूत्रम् अस्ति अव्यवहितम्, अग्रिमं सूत्रं तृन्।
कथयति धातोस्तृन् प्रत्ययः स्यात् तच्छीलादिषु कर्तृषु एवं खलु। तच्छीले उदाहरति कर्ता कटमिति एवं खलु। तृन् इत्यत्र तच्छील तद्धर्म तत्साधुकारिषु नाम तत्र आक्वेस्तच्छील तद्धर्म तत्साधुकारिषु इत्यस्मात् सूत्रात् एते त्रयः अर्थाः अत्र सम्बध्यन्ते। तत्र किमुक्तं तच्छीले उदाहरति कर्ता कटमिति नाम कटकरणक्रियाशील इत्यर्थः। न लोकाव्यय इति षष्ठी निषेधः न लोकाव्यनिष्ठा कर्तॄणां कथयति। न लोक इति सूत्रे तृन् इत्यनेन लटश्चत्रि इति आरभ्य एतत् सूत्रस्थनकारेण प्रत्याहाराश्रयणात् एवं खलु। एषा प्रत्याहारचर्चा च न लोकाव्यनिष्ठा कर्तॄणाम् इत्यत्र अस्माभिः विस्तरेण कृता अस्ति, अतः पुनः अत्र वक्तव्यमिति नास्ति। सम्यक्। ततः कथयति तद्धर्मणि यथा मुण्डयितारः शाविष्ठायना भवन्ति ऊढां वधूम्। एतद् मूलेन दत्तमस्ति प्रायः न मूलेन दत्तमस्ति तृण्णन्तमिदं रूपं वर्तते। मुण्डयितारः शाविष्ठायनाः भवन्ति ऊढां वधूम्। शाविष्ठायना नाम देशविशेषीयाः वधूमुण्डनं स्वधर्म इत्यनुष्ठातार इत्यर्थः। नाम वध्वाः मुण्डनमेव ते कुर्वन्ति इति तद्धर्मविषयः अत्र गम्यमानः वर्तते। अतः मुण्डयितारः तृन् प्रत्ययः अत्र तद्धर्मार्थे वर्तते। सम्यक्। इदानीं साधुकारिणी तत्साधुकारिणी कथयति कर्ता कटम् इत्येव उदाहरणं। तत्र कर्ता कटम् इत्येव उदाहरणं भवति इति। कटं साधु करोति इत्यर्थः। कोऽर्थः? कटं साधु करोति। आम्, कर्ता कटम् इति तु वस्तुतः तत्र तद्धर्मार्थेन भवितुमर्हति। कटकरणमेव कस्यचित् धर्मः भवेत् वा? यदि तथा विवक्षा अस्ति कदाचित् भवेदपि। अस्तु इति तृन् इति सूत्रगतः विशेषः अस्ति। इतः अग्रे सूत्रेषु तच्छील तद् नाम एतसूत्रादारभ्य तच्छील तद्धर्म तत्साधुकारिणः अर्थाः बुद्धौ स्थापनीयाः। अग्रे इष्णुच् प्रत्ययविधायकं सूत्रं पठ्यमानं वर्तते। व्याख्याता कथयति अलङ्क्रिया इति इङ्गितं करोति। मूले सूत्रं पश्यामश्चेत् अलङ्क्रिय निराक्रिय प्रजनोत्पचोत्पतोन्मदरुच्यपत्रपवृधुर्तुसहचर इष्णुच् इति। तत्र अलङ्क्रिय निराक्रिय प्रजनोत्पचोत्पतोन्मदरुच्यपत्रपवृधुसहचरः इति पञ्चमी विभक्तेः एकवचनान्तं पदं भवति। सम्यक्। इष्णुच् इति तु प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तं भवति। अलङ्क्रिये इत्यादिपदं तु पञ्चम्येकवचनमित्युक्तमेव। तत्र समाहारद्वन्द्वः अस्ति। अतः केषां समाहारद्वन्द्वः अस्ति इति व्याख्याता कथयन् अस्ति। पश्यन्तु। अलङ्क्रिय निराक्रिय प्रजन उत्पच उत्पत उन्मद रुचि अपत्रप ऋतु ऋधुः सह चर 12 सन्ति एते। अतः एव कथयति व्याख्याता येषां द्वादशानां द्वन्द्वात् पञ्चमी कथयति एभ्यः ताच्छीलादिषु कर्तृषु इष्णुच् स्यात्। एवं खलु। ताच्छीलादिषु कर्तृषु गम्यमानेषु धातोः इष्णुच् इति प्रत्ययः भवति इति अलङ्क्रियेत्यादिसूत्रस्य अर्थो भवति।
अयमर्थः अत्र बुद्धौ स्थापनीयः। तत्र ततः परमेव अग्रे अत्र विषयः अवगन्तुं शक्यते। ततः अग्रे कथयति व्याख्याता। व्याख्याता कथयति इत्यादीति अर्थः कर्तव्यः खलु आदौ। सूत्रस्य अर्थः कः भवति इति चेत् तच्छील तद्धर्म तत्साधुकार्येषु अर्थेषु गम्यमानेषु अलम् इति उपबोधात् क्रियधातोः निर अपि च आङ् उपसर्गपूर्वकात् क्रियधातोः प्र उपसर्गपूर्वकात् जनधातोः उदुपसर्गपूर्वकात् पचधातोः उदुपसर्गपूर्वकात् पतधातोः उदुपसर्गपूर्वकात् मदधातोः रुचधातोः अपौपसर्गपूर्वात् त्रपधातोः वृतधातोः वृतधातोः चरधातोः चरधातोश्च कर्तरि इष्णुच् प्रत्ययः भवति इति सूत्रस्य अर्थः। सम्यक्। अलङ्करिष्णुः इत्यादिः। तर्हि अलङ्कृ अस्मात् इष्णुच् इति प्रत्ययः। इष्णुचः इष्णु इति अवशिष्यते। धातोः गुणः रपरसन् प्रवर्तते। अलङ्करिष्णु। सम्यक्। ततः मकारस्य अनुस्वारः अनुस्वारस्य परसवर्णत्वात् अलङ्करिष्णुः अलङ्करिष्णुः अलङ्करिष्णु अलङ्करिष्णवः इति अत्र उदाहरणं सिद्ध्यति। अलङ्कर्तुं स्वभावः अथवा धर्मः अथवा तत्र तत्साधुकारी यः भवति सः अलङ्करिष्णुः इति भवति। प्रजन इत्यस्य प्रजनिष्णुः अग्रे कः अस्ति शब्दः नाम धातुः। उत्पच इत्यस्य व्याख्यात्र उत्पचिष्णुः इति प्रदत्तं वर्तते। उत्पत् इत्यस्य उत्पत्तिष्णुः उन्मद इत्यस्य उन्मदिष्णुः रुच इत्यस्य रोचिष्णुः अप उपसर्गपूर्वात् त्रपधातोः अपत्रपिष्णुः वृत इत्यस्य वर्तिष्णुः वृद्ध इत्यस्य वर्धिष्णुः सह इत्यस्य सहिष्णुः चर इत्यस्य चरिष्णुः इति अत्र इमानि उदाहरणानि सूत्रे भवन्ति। इत्येव च इत्येतावान् च विशेषः प्रकृते भवति। अग्रिमं सूत्रम् अत्र पठामः। अग्रे सूत्रं भवति अणेश्छन्दसि। अणेः इति पञ्चम्यन्तं छन्दसि इति सप्तम्यन्तम्। आक्वेस्तच्छील तद्धर्म तत्साधुकार्यषु तच्छील तद्धर्म तत्साधुकार्यषु इत्यनुवर्तते। अलङ्क्रिय निराक्रिय प्रजनोत्पचोत्पतोन्मदरुच्यपतृवृद्धुसहचरेष्णुचित्तः इष्णुचित्यनुवर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र सम्बध्यन्ते। कः अर्थः इति चेत् अण्यन्तात् धातोः इष्णु च स्यात् छन्दसि इत्यर्थः। वीरुधः पारयिष्णवः इति। सम्यक्। अत्र प्रुपालनपूर्णयोः इति धातुः भवति। तस्मात् णिच् एवं खलु पारि इति जायते। अणेश्छन्दसि इत्यनेन इष्णुच् पारि इष्णुच्। धातोः गुणः अयादेशः नैव पारि इष्णुच् इत्यवस्थायां तत्र व्याख्याता कथयति पृधातुरण्यन्तात् इष्णुचि णेर्लोपं बाधित्वा अयामन्ताल्वा यतनविष्णुषु इति अयादेशः भवति। अतः पारय इष्णुच् पारयिष्णु इष्णुचः इष्णु इत्येव अवशिष्यते। पारयिष्णु बहुवचने पारयिष्णवः गुरवः इति वद पारयिष्णवः इति रूपम् अत्र सिद्धं भवति। व्याख्याता कथयति इदं सूत्रं वैदिकप्रक्रियायामेव व्याख्यातुमुचितम्। यतो छन्दोविषयः अयं भवति खलु। अस्तु अग्रे पठामः। अग्रे
सूत्रं भवति भुवश्च इति। तत्र भुवः इति पञ्चम्यन्तं पञ्चमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदम् अग्रिमं भवति। तदेव तच्छील तद्धर्म तत्साधुकारिषु इति अधिकारः अनुवर्तते। ततश्च अणेश्छन्दसि इत्यतः छन्दसि इति अलङ्क्रिय निराक्रिय इत्यादितः इष्णुच् इति च अत्र अनुवर्तते। छन्दसि इत्येव अस्तु। तत्र सूत्रार्थः द्रष्टव्यः। व्याख्याता कथयन् भूधातोः इष्णुच् स्यात् तच्छीलादिषु छन्दसि इत्यर्थः। अण्यन्तार्थ अयमारम्भः। एवं खलु पूर्वं तु अणेश्छन्दसि इत्युक्तं, परन्तु अयं तु अण्यन्तार्थः आरम्भः उक्तः वर्तते। भविष्णुः इति तदेव तच्छीलः नाम भवितुं शीलं यस्य अथवा भवनशीलवान् यः, तद्धर्मो वा अथवा तत्साधुकारी वा यः सः भविष्णुः भवति। भूधातोः इष्णुचि धातोः गुणः अवादेशः भविष्णुः इति सिद्ध्यति। सम्यक्। अग्रे व्याख्याता कथयति कथं तर्हि जगत्प्रभोः अप्रभविष्णुवैष्णवम् इति। एवं खलु। निरङ्कुशाः कवयः इति कथयति। नाम तत्र भुवश्च इति छन्दसः खलु विषयः। अतः केनचन कविना जगत्प्रभोः अप्रभविष्णुवैष्णवम् इति। अप्रभविष्णु इति प्रयोगः कथं कृतः, लोके कथं प्रयोगः इष्णुजन्तः कृतः इति जिज्ञासायां तत्र उक्तं निरङ्कुशाः कवयः। कवयस्तु निरङ्कुशाः भवन्ति। ते सर्वं व्याकरणं न पश्यन्ति, वेदः लोकः इति न पश्यन्ति, सर्वं सर्वत्र प्रवेशयन्ति। तेषाम् उपरि अस्माभिः अङ्कुशः स्थापयितुं न शक्यते। एवं खलु। अतः पाणिनेः परिधेः बहिरेव अयं प्रयोगः, परन्तु कविप्रयोगसामर्थ्यात् स्वीक्रियते तावदेव। एवं खलु। अग्रे कथयति चकारः अनुक्तसमुच्चयार्थः भुवश्च इत्यत्र। भ्राजिष्णुरिति वृत्तिः। एवं खलु। अनुक्तसमुच्चयार्थः वर्तते, नाम यः विषयः नोक्तः तदर्थमपि। अतः भ्राजधातुरपि भ्राजिष्णुः इति प्रयोगः वृत्तौ साधितः दृश्यते इति। अग्रे कथयति एवं क्षयिष्णुः वा न वा। भ्राजधातोः इष्णुचि भ्राजिष्णुः। क्षयिष्णुः इत्यत्र क्षीधातोः इष्णुचि क्षयिष्णुः इति रूपं धातोः गुणे आदेशस्य कृते सिद्ध्यति। वस्तुतः लोके नायं, परन्तु वृत्तिकारेण प्रकारान्तरेण सिद्धिः कृता वर्तते। अग्रे कथयति नैतद्भाष्ये दृष्टम्। इदानीम् अत्र एकः विषयः कः नाम अनुक्तसमुच्चयार्थः यः स्वीक्रियमाणः अस्ति, तर्हि अनुक्तः तु तत्र विषयः अछन्दस्कोऽपि भवितुमर्हति। नाम छन्दसि इति उक्तं खलु, लौकिकोऽपि विषयः भवितुमर्हति। एवमेव तत्र मम छात्रदशा स्मर्यते मया। तत्र काचित् परिषद् कृता आसीत् विद्यापीठे। परिषदः नाम कृतमासीत् स्पर्धिष्णुपरिषत्। तर्हि तत्र इष्णुच् प्रत्ययः कथम् इति अस्मत् प्राचार्यैः, तदानीन्तनप्राचार्यैः श्रीमद्भिः वेम्पटिकुटुम्बशास्त्रिवर्यैः पृष्टं सभायां।
परन्तु तदा कौमुद्याः इदं स्थलं पठितं स्यादपि, परन्तु अथवा काशिकायाः इदं स्थलं तु काशिका तु न पठिता आसीत्, कौमुद्याः इदं स्थलं पठितुं स्यादपि, परन्तु स्मरणे नासीत्, अथवा तावत् विचारं कर्तुं बुद्धेः सामर्थ्यं नासीद् वा इति। अतः अनुक्तसमुच्चयकोटौ तत्र प्रयोगानुसारम् इष्णुच् प्रत्ययस्य निर्वाहः कर्तुं शक्यः इति तत्र काशिकाकारमतं पुरस्कृत्य प्रतिपादयितुं शक्येत इति अहं चिन्तयामि। अस्तु इति एतावान् विशेषः भुवश्च इत्यत्र भवति। अग्रे सूत्रं पठामः, अग्रिमं सूत्रं पठामः। व्याख्याता कथयति ग्लाजिस्थश्च, मूलं पश्यामश्चेत् ग्लाजिस्थश्च ग्स्नुः इति दृश्यते सूत्रम्। तत्र ग्लाजिस्थः इति पञ्चम्यन्तं पदं, पञ्चमीविभक्तेः एकवचनान्तं, च इति अव्ययपदं, ग्स्नुः इति प्रथमान्तं। ग्लाश्च जिश्च स्थाश्च एतेषां समाहारद्वन्द्वः भवति, एवं खलु। तस्मात् ग्लाजिस्थः समाहारेऽपि पुंस्त्वं तु प्रकृते सौत्रम्, अन्यथा नपुंसकत्वं चेत् ह्रस्वनुंसकप्रातिपदिकस्य इति भवति स्म, ग्लाजिस्थात् इति वक्तव्यमासीत्। परन्तु ग्लाजिस्थाः इति प्रथमा विभक्तेः एकवचने यदि अस्ति आकारान्तशब्दः, तस्य प्रथमाविभक्तेः एकवचने ग्लाजिस्थाः इति यदि अस्ति तर्हि विश्वपा इतिवत् पञ्चम्यां विश्वपः इति भवति, तद्वत् प्रकृते ग्लाजिस्थः इति, तत्तु पुंसि एव सम्भवति। अतः समाहारेऽपि पुंस्त्वं सौत्रम् अत्र अवगन्तव्यम्। सम्यक्। छन्दसि इति निवृत्तम्, एवं खलु। व्याख्याता कथयति व्याख्यानादिति भावः, एवं खलु। ततः अग्रे कथयति चाद्भुव इत्यनुकृष्यते, भुवश्च इत्यस्मात्, यतः च ग्रहणमत्रापि वर्तते खलु। अग्रे कथयति ग्लाजिस्था येषां द्वन्द्वात् पञ्चमी, ग्लाजिस्था भू, नाम सूत्रार्थं कथयन्नस्ति अधुना। ग्लाजिस्था भू इत्येतेभ्यः क्स्नुः स्यात्, तच्छीलादिष्वित्यर्थः, ककारः इत्। अग्रे कथयति स्थास्नुः इत्यत्र कित्वलक्षणं घुमास्था इति त्वमाशङ्क्याः गिदयमिति। परन्तु व्याख्याता किं कथयन्नस्ति, ककारः इत्, ककारस्तु न खलु दृश्यते, गकारः दृश्यते। कथयति गिदयं, मूले उक्तं खलु गिदयन्, न तु कित्। सूत्रे चर्त्वेन ककारनिर्देशः इति भावः, परन्तु सूत्रे तु व्याख्यातुः पुरतः यः पाठः स्यात् तत्र क्स्नुः स्यात् कदाचित्, अत्र तु अस्माकं पुरतः तु ग्स्नुः इत्येव दृश्यमानं वर्तते। अस्तु, गित्वान्नगुण इति मूले उक्तं खलु, तत्र गित्वान्नगुणः, ततः पूर्वं किमुक्तं, ककारः इत् नाम स्थास्नु इत्यत्र कित्वलक्षणं घुमास्था इति एवमेवं, नाम तेन इत्त्वं न भवति, यतः कितपरकत्वं नास्ति, परतः गित् अस्ति इति भावः। अस्तु, कित्वान्नगुणः, परन्तु ततः पूर्वं मूले उदाहरणं साधितं खलु ग्लास्नुः, तर्हि अत्र धातुः कः, ग्लै हर्षक्षये, आदेश उपदेशेन आत्वं भवति, ग्स्नु प्रत्ययः, तस्य स्नु इति अवशिष्यते, ग्लास्नु विभक्तिकार्ये कृते ग्लास्नुः इति रूपं सिद्धं भवति। ततः जि धातोः विषये उच्यमानं वर्तते, गित्वान्नगुणः कथयति क्ङिति च इत्यत्र गस्य चर्त्वेन ककारान्तरप्रश्लेषादिति भावः, एवं खलु। क्ङिति च इत्यनेनैव अत्र निषेधः भवति, नाम क्ङिति च इत्यत्र गितोपि अन्तर्भावः वर्तते इति भावः। अतः जेष्णुः इति न भवति, जिष्णुः इत्येव भवति इति भावः। जिधातोः इष्णुजन्तः अयं प्रयोगः, अथवा इदमुदाहरणं साधितम्, इष्णुजन्तं। स्था धातुः अस्ति अग्रे,
तत्र तु स्थास्नुः इति साधितं चाद्भुवः एवं खलु भूषणुः इति कथयति अग्रे। ननु भूषणु इत्यत्र इट् स्यात् यतः पूर्वं भविष्णुः इति रूपं साधितं खलु अस्माभिः। कथयति शुकः किति इति शुकः किति इति कितः एव इणनिषेधात् एवं खलु। अस्य च गित्वात् इत्यत आह शुक इति मूले पश्यन्तु। शुकः किति इत्यत्र गकारप्रश्लेषान् नेट् प्रश्लेषादिति चर्त्वेन् इति भावः। नाम तत्रापि गकारः प्रश्लिष्टः वर्तते। शुकः कितिति क् इति क् नाम तत्र अपरः ककारः वर्तते, सः प्रश्लिष्टः वर्तते। तस्य लोपः तु कथं कृतः इति द्रष्टव्यम्। अन्यथा सूत्रे ककारद्वयस्य श्रवणं खलु स्यात् एवं खलु। अतः प्रकृते ग्स्नौ शुकः किति इत्यनेन अनिट् त्वम् अत्र भवति इति भावः। अतः भूषणुः इति रूपं सिद्धं भवति इति भावः। सम्यक्। अत्र वार्तिकं पठ्यते अग्रे। किं दंशेश्छन्दस्युपसङ्ख्यानम् इति। वार्तिकविषये व्याख्यात्रा किमपि नोक्तं। वार्तिकस्य अर्थः अस्माभिः एव पठनीयः। नाम छन्दसः विषये अथवा वेदे दंशधातोः ग्स्नुप्रत्ययस्य उपसङ्ख्यानं कर्तव्यमिति भावः। दङ्क्ष्णवः पशवः एवं खलु। तर्हि दंशधातुः भवति नोपधः एषः। दंशेश्चोपसङ्ख्यानमिति न ग्स्नुप्रत्ययः स्नु इति अवशिष्यते। अनितां हलुपधायाः इति इत्यनेन नकारस्य लोपस्तु न भवति एवं खलु। कुतः? यतः ग्स्नुप्रत्ययः कित्वं न भजते। अतः दंश स्नु व्रश्च इत्यनेन शकारस्य ककारः क्षन्तव्यः शकारस्य षकारः षडोः कः इत्यनेन ककारः ततः दङ्क् स्नु षत्वं दङ्क्ष्नु णत्वं दङ्क्ष्णु तस्य बहुवचने दङ्क्ष्णवः दङ्क्ष्णवः पशवः इति प्रयोगः सिद्धः भवति इति वेदस्य विषयः अत्र उक्तः। ग्स्नु प्रत्ययविधायकं सूत्रमत्र पठितम् इति कृत्वा उक्तः। अन्यथा वैदिकप्रकरणे एव इदं वक्तुम् उचितम् इति भावः। अग्रे सूत्रं वर्तते, व्याख्याता इङ्गितं करोति। त्रसि गृधि मूले पश्यामश्चेत् त्रसि गृधि दृशि कृष्पे त्रसि गृधि धृषि क्षिपेः क्नुः इति। तत्र त्रसिश्च गृधिश्च धृषिश्च क्षिपिश्च त्रसि गृधि धृषि क्षिपिः सौत्रं पुंस्त्वम् अत्रापि। तस्मात् त्रसि गृधि धृषि क्षिपेः सम्यक् क्नुप्रत्ययः भवति। तर्हि त्रसि उद्वेगे ईदित् त्रस् अवशिष्यते, क्नु इत्येतस्य नु अवशिष्यते, त्रस्नुः इति रूपं भवति। गृधधातोः गृधु अभिकाङ्क्षायां गृध्नुः क्नुप्रत्यये गृध्नुः क्नोः कित्वात् गुणः भवति। त्रस् इत्यत्र च उपधा वृद्धेः तु प्रसङ्गः एव नास्ति। अस्तु। धृष्णुः धृषधातोः तद् ञधृषा प्रागल्भ्ये इत्यस्ति खलु। धृषधातोः क्नुप्रत्यये धृष्णुः णत्वम् अत्र भवति। धृष्णुः इत्यत्र गृध्नुः इत्यत्र तु धकारव्यवधानात् णत्वं न भवति। एवं क्षिपधातोः क्षिपप्रेरण इति धातोः क्नौ क्षिप्नुः इति रूपं सिद्धं भवति। वस्तुतः क्षिप्नुः इत्यत्र णत्वं प्राप्तं भवति खलु। क्ष रसाभ्यां परतः पकारेण व्यवधानमस्ति। अटकुपु पवर्गे पकारः आगच्छत्येव खलु, तथापि णत्वं न दृश्यते चेत् क्षुब्नादिषु अयं शब्दः अस्ति वा इति द्रष्टव्यं। क्षुब्नादिगणे अयं शब्दः साक्षात् न दृश्यते, तथापि णत्वाभावः तु
अत्र द्रष्टव्यः कथं यतः णत्वं तु प्राप्यमाणं क्षिप्णुः इति कथं न स्यात् क्षिप्णुः इत्येव कथं काशिकायामपि क्षिप्णुः इत्येव अस्ति यदि क्षिप्णुः इत्येव शिष्टप्रयोगः तर्हि क्षुब्नादिगणे अन्तर्भावात् णत्वं वारयितुं शक्यते परन्तु गणे अयं शब्दः न दृश्यमानः अस्ति चिन्तनीयमत्रापि अस्तु इति एतावान् विशेषः अस्मिन् सूत्रे भवति अग्रे घिनुणप्रत्ययविधायकं सूत्रमस्ति तद् वयम् अग्रिमे पाठे पठिष्यामः अद्यतनपाठः अत्रैव उपसंह्रियते मङ्गलं कुर्मः श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहृदिवं तौष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च पूर्वकृदन्तप्रकरणस्यास्य द्वात्रिंशः पाठः एष सम्पन्नताङ्गतः नमः सर्वेभ्यः श्रोतृभ्यः